ವೀಕ್ಷಕರಿಗೆ ನಮಸ್ಕಾರ ವಿಷ್ಣು ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಇದನ್ನು ದಾರಿದ್ರ್ಯ ಪರಿಹಾರಕ್ಕೆ ಮತ್ತು ದುಃಖ ನಿವಾರಣೆಗೆ ಮತ್ತು ಸಂಪತ್ತಿನ ಲಾಭಕ್ಕಾಗಿ ಈ ಅಷ್ಟೋತ್ತರವನ್ನು ನಾವು ಹೇಳ್ಕೊಳ್ಬೋದು ಈಗ ಶುರು ಮಾಡೋಣ ಓಂ ಕೃಷ್ಣಾಯ ನಮಃ ಓಂ ಕೇಶವಾಯ ನಮಃ ಓಂ ಕೇಶಿ ಶತ್ರವೇ ನಮಃ ॐ सनातनाय नमः ॐ कंसारवे नमः ॐ धेनुकारये नमः ॐ शिशुपालरिपवे नमः ॐ प्रभुवे नमः ॐ यशोदानन्दनाय नमः ॐ शये नमः ॐ पुण्डरेकनिभेक्षणाय नमः ॐ दामोदराय नमः ॐ जगन्नाथाय नमः ॐ जगत्कर्त्रे नमः ॐ जगत्प्रियाय नमः ॐ नारायणाय नमः ॐ बलिध्वंसिने नमः ॐ वामनाय नमः ॐ अदितिनन्दनाय नमः ॐ विष्णवे नमः ॐ यदुकुलश्रेष्ठाय नमः ॐ वासुदेवाय नमः ॐ वसुप्रदाय नमः ॐ अनन्ताय नमः ॐ कैटभारये नमः ॐ मल्लजिते नमः ॐ नरकान्तकाय नमः ॐ अच्युताय नमः ॐ श्रीधराय नमः ॐ श्रीमते नमः ॐ श्रीपतये नमः ॐ पुरुषोत्तमाय नमः ॐ गोविन्दाय नमः ॐ वनमालिने नमः ऋषिकेशाय नमः ॐ अखिलार्तिज्ञे नमः ॐ नृसिंहाय नमः ॐ दैतशत्रवे नमः ॐ देवाय नमः ॐ जगन्मयाय नमः ॐ भूमिधारिणे नमः ॐ महाकूर्माय नमः ॐ वराहाय नमः ॐ पृथ्वीपतये नमः ॐ वैकुण्ठाय नमः ॐ पीतवाससे नमः ॐ चक्रपाणये नमः ॐ गदाधराय नमः ॐ शङ्खभृते नमः ॐ पद्मपाणये नमः ॐ नन्दकिने नमः ॐ गरुडध्वजाय नमः ॐ चतुर्भुजाय नमः ॐ महासत्वाय नमः ॐ महाबुद्धये नमः ॐ महाभुजाय नमः ॐ महोत्सवाय नमः ॐ महातेजसे नमः ॐ महाबाहुप्रियाय नमः ॐ प्रभवे नमः ॐ विश्वक्सेनाय नमः ॐ शाङ्गण्णे नमः ॐ पद्मनाभाय नमः ॐ जनार्दनाय नमः ॐ तुलसीवल्लभाय नमः ॐ अपाराय नमः ॐ परेशाय नमः ॐ परमेश्वराय नमः ॐ <ोम> परमक्लेशहारिणे नमः ॐ परत्रसुकदाय नमः ॐ परस्मै नमः ॐ हृदयस्थाय नमः ॐ अम्बरस्ताय नमः ॐ अयाय नमः ॐ मोहदाय नमः ॐ मोहनाशनाय नमः ॐ समस्तपातकध्वंसिने नमः ॐ महाबलबलान्तकाय नमः रुक्मिणीरमणाय नमः ॐक्मिप्रतिज्ञाखण्डनाय नमः ॐ महते नमः ॐ दामभद्धाय नमः ओ क्लेशहिणे नम ओं गोवर्धनधराय नम ओं हर ये नम ओं पूतनाकार नम ओं यमर्लाजुन भंजनाय नम ओं उपेन्द्रा नम ओं विश्वमूर्त नम ओं व्योम पदय नम ॐ सनातनाय नमः ॐ परमात्मने नमः ॐ परब्रह्मणे नमः ॐ प्रणतार्तिविनाशाय नमः ॐ त्रिविक्रमाय नमः ॐ महामायाय नमः ॐ योगविदे नमः ॐ विष्टरश्रवंसे नमः ॐ श्रीनिधये नमः ॐ श्रीनिवासाय नमः ॐ यज्ञभोक्त्रे नमः ॐ सुखप्रदाय नमः ॐ यज्ञेश्वराय नमः ॐ रावणारये नमः ॐ प्रलम्भाग्नाय नमः ॐ अक्षयाय नमः ॐ अव्ययाय नमः